जय गुरु जी। ओम नमः शिवाय। शिवजी सदा सहाय। ओम नमः शिवाय। गुरुजी सदा सहाय। श्री शिव महापुराण कोटि रुद्र संहिता अध्याय 35। अतः पंचत्रिंशो अध्याय। श्री गणेशाय नमः। श्री सांब शिवाय नमः। सूत उवाच श्रूयतां मो ऋषिश्रेष्ठः येन तुष्टो महेश्वरः तदहं कथाम्याद्यं शैवं नाम सहस्त्रकम्। विष्णु उवाच शिवो हरो मृडो रुद्रः पुष्करः पुष्पलोचनः अर्तिगम्यः सदाचारः सर्वशम्भुर्महेश्वरः चन्द्रापीडाश्च चन्द्रमौलिर्विश्वः विश्वम्भरेश्वरः वेदान्तसारसन्दोहः कपाली नीललोहितः ध्यानधरो परिच्छेद्यो गौरीभरतगणेश्वरः अष्टमूर्तिर्विश्वमूर्तिर्स्त्रीवर्गः सर्गसाधनः ज्ञानगम्यो धृणप्रज्ञो देवदेवस्त्रिलोचनः वामदेवो महादेवो पटिपरिवृढो दृढः विश्वरूपो विरूपाक्षो वागीशः सुरसत्तमः सर्वप्रमाण संवादी वृषांको वृषवाहनः ईशः पिनाकी खट्वांगी चित्रवेशचिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्मांड जजटिः कालकालः कृतवासः सुभगः प्रणतात्मकः उन्नतः पुरुषयोज्योषः दुर्वासा पुरुषासनः दिव्यायुधः स्कन्दगुरुः परमेष्ठी परात्परः अनादिमृत्युनिधनो गिरीशो गिरिजाधवः कुबेरबन्धु श्रीकण्ठो लोकवर्णो सतोममृदुः समाधिवेद कोदण्डी नीलकण्ठ परश्वधिः विशालाक्षो मृगव्याध सुरेश सूर्यतापनः धर्मथक्ष्य क्षमाक्षेत्रम् भगवान् भगनेत्रभितिः उग्र पशुपति सताक्षर्य प्रिय भक्त परान्तपः दाता दया करो दक्षः कपरदरी कामशासनः संशां निलयः सूक्ष्मः संशानस्तो महेश्वरः लोककर्ता मृगपते महाकर्ता महौषधिः सोमोऽपि अमृतपः सौम्यो महा तेजा महाधुतिः तेजोमय अमृतयो अन्नमयश्रः सुधापतिः उत्तमो गोप्तिर्गोप्ता ज्ञानगम्य पुरातनः नीतिसुनीति शुद्धात्मा सोमः सोम सोमतरः सुखी अजातशत्रु आलोका संभव्यो हव्यवाहनः लोकाकरो दिवेदकरः सूत्रकरः सनातनः महर्षि कपिलाचार्यो विश्वदीप्तिस्त्रिलोचनः पिनाकपाणिर्भूदेवः स्वस्ति दिक्स्वस्ति कृतसुधिः धृतात्मा धामकरः सर्वगः सर्वगोचरः ब्रह्मास्रगि विश्वश्रीसर्गः कर्णिकारप्रियः कविः शाखो विशाखो गोशाखा शिवोऽभिषगनुत्तमम् गङ्गापल्वदोकौ भव्यपुष्कलः स्थपति स्थिरः विजितात्मा विधेयात्मा भूतवाहनसारथिः सगणो गणकायश्च सुकीर्तिश्छिन्नसंशया
कामदेवो कामपालो भस्मा भस्मोद्धूलितः विग्रह भस्मप्रियो भस्मशाही कामी कान्तकृतागमः सामव्रतो अनिवृत्तात्मः धर्मपुञ्ज्य सदाशिवः अकल्मषविष्पुण्यात्मा चतुर्बाहुर्दुरासदः दुर्लभो दुर्गमो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सतन्तुर्वर्धनः शुभाङ्गो लोकसारङ्गो जगदीशो जनार्दनः भस्मशुद्धिकरो भीरुर्रोजस्वी शुद्धविग्रहः असाध्यसाधुसाध्यश्च मृत्युमर्कटरूपधृकः हिरण्यरेता पौराणो रिपुजीवहरो बलिः महाह्रदो महागर्ता सिद्धो वृन्दारविन्वन्दितः व्याघ्रचर्माम्बरो व्याली महाभूतो महानिधिः अमृतोऽमृतं श्रीमान् पञ्चजन्यप्रभजनः पञ्चविंशतितत्त्वस्थः पारिजातः परात्परः सुलभः सुव्रतः सूर्यो वाङ्गमयैकनिधिर्निधि वर्णाश्रम गुरुवर्णी शत्रुजित्रुतापनः आश्रमः शपणः शामो ज्ञानवान् चलेश्वरः प्रमाणभूतो दुर्जय सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणाराशिर्गुणकरः सत्यसत्यपरो दीनो धर्माङ्गो धर्मशासनः अनन्तदृष्टिरानन्दो दण्डो दम्यतादमः अभिर्चार्यो महामायो विश्वकर्मविशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेष प्रच्छन्नो जितकामो अजितप्रियः कल्याणप्रकृतिकल्पः सर्वलोकप्रजापतिः तरस्वी तारको धीमान् प्रधानप्रभुर्वयः लोकपालो अनन्तात्मा च कल्पादिकमलेक्षणः वेदशास्त्रज्ञतत्त्वज्ञो नियमो नियमाश्रयः चन्द्रसूर्यशनिर्केतुर्वाङ्गो विद्रुमच्छविः भक्तिवश्य परब्रह्म मृगबाणरूपोऽधनु अनुगः अद्रिदयालः कान्तः परमात्मः जगद्गुरुः सर्वकमलयतुष्टो माङ्गल्यो मङ्गलावृतः महातपः दीर्घतपः स्थविष्ठः स्थविरो ध्रुवः संवत्सरो व्याप्ति प्रमाणां परमन्तपः संवत्सकरो मन्त्रः प्रत्ययः सर्वतापनः अजः सर्वेश्वरः सिद्धो महातेजा महाबलः योगी योग्यो महारेता सिद्धि सर्वादिग्रह वसुर्व सुमना सत्य सर्वपापहरो हरः सुकीर्ति शोभना सृगवी वेदांगो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनाथो दुराधरः अमृतः शाश्वतः शान्तो बाणहस्ता प्रतापवान् कमण्डलुधरो धन्वी ह्वावङ्गमनसगोचरः अतीन्द्रियो महामायः सर्ववाचश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्योर्भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महाधुतिः अनिर्देश्य वपु श्रीमान् सर्वचार्यमनोगतिः
बहुश्रुतिर्महामायो नित्यात्मा ध्रुवो ध्रुवः ओजस्तेजो धुतिधरो जनकः सर्वशासनः नृत्यप्रियो नित्यनृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरो बुधो मन्त्रः समानः सारसम्पल्लवः युगादिकृत युगावतारो गम्भीरो वृषवाहनः इष्टोविशिष्टशिष्टेष्टः सुलभसारशोधनः तीर्थरूपतीर्थनाम तीर्थदृश्यस्तु तीर्थदः अपानधिर्धिष्ठानः दुर्जयो जयकालवितः प्रतिष्ठति प्रमाणज्ञो हिरण्यकवचो हरि विमोचनः सुरगणो विधेशो बिन्धु संश्रया वातरूपो मलोन्मयि विकर्ता गहनो गृह करणं कारणं कर्ता सर्वबन्धनविमोचन व्यवसायो व्यवस्थान स्थानदो जगदाद्रजः गुरुदो ललितो भेदो भावात्मिन् संस्थितः वीरेश्वरो वीरभद्रो वीरासनविधि कुरुः वीरचूडामणिर्वेता चिदानन्दो नन्दीधरः आज्ञाधरस्त्रिशूली च शिपिवृष्टशिवालयः बालखिल्यो महावीर सतिमांशुर्भिधरः खगः अभिरामः सुशरणः सुब्राह्मण्यः सुधापतिः माधवा कौशिको गोमन्विराम सर्वसाधनः ललाटाक्षो विश्वदेहा सारा संसारचक्रवृतः अमोघदण्डो मध्यस्थो हरिणो ब्रह्मवर्चसः परमार्थपरमो मयि सन्वरो व्याघ्रलोचनः रुचिर्बहुरुचिर्वध्यो वाचस्पतिर्हस्पतिः रविर्विरोचनस्कन्दा शास्ता वैवस्तो यमः युक्तिरुन्नतकीर्तिश्च सानुरागपुरचयः कैलासाधिपतिकान्तः सवितः रविलोचनः विश्वतमो वीतभयो विश्वभर्ता निवारितः नित्यो नित्यकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवो विश्वसहो ध्येयो दुःस्वप्ननाशनः उत्तरणो दुष्कृतः विज्ञो दुस्सहो भवः अनादिर्भूर्भवो लक्ष्मी किरीटी त्रिदशाधिपिः विश्वगोप्ता विश्वकर्ता सुवीरो रुचिराङ्गदः जननो जन्मजन्मादि प्रीतिमानाति मन्ध्रुवः वसिष्ठकश्यपयो भानुर्भीमो भीमपराक्रमः प्रणवा सतपथाचारो महाकोशो महाधनः जन्माधिपो महादेवा सकलागमपरागः तत्त्वं तत्त्वविदेकात्मा विभुर्विष्णुर्विभूषणः ऋषिर्ब्राह्मण ऐश्वर्यजन्ममृत्युजरातिकः पञ्चतत्त्वसमुत्पत्ति विश्वरदेशो विमलोदयः अनाद्यन्तो हात्मयोर्योनिर्वत्सलो भक्तलोकाधिक गायत्रीवल्लभः प्रांशुर्विश्वासः प्रभाकरः शिशुर्गिरिरतः सम्राट् सुशेषणः सुरशत्रुः अनेमिरिष्टनेमिश्च मुकुन्दो विगतज्वरः स्वयं ज्योतिर्महाज्योतिरनुर्ज्योतिर्चञ्चलः पिङ्गलः कपिल शमर्षुर्बलेन स्त्रयन्यति तनुः ज्ञानस्कन्दो महानीतिर्विश्वोत्पत्तिरुपल्लवः भगो विश्वासनादित्यो गतपारो बृहस्पति कल्याणगुणनामा च पापाः पुण्यदर्शनः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः नक्षत्रमाली नाकेश स्वाधिष्ठानषडाश्रयः पवित्रपापनाशश्च मणिपूरो नभो गति हर्तपुण्डरीकामासीन शक्रशान्तिर्भुजगशयनः
वृषाकपिः ऊषणो गृहपति कृष्ण समर्थोर्नर्थनाशनः अधर्मशत्रुर्ज्ञेय पुरुहूतपुरुश्रुतः ब्रह्मगर्भो बृहद्धर्मो धर्मधेनुर्धनागमः जगदृत्तेषि सुगतः कुमार कुशलागमः हिरण्यवर्णो ज्योतिष्मान् भूतरतो ध्वनिः आरोग्यो नयनाध्यक्षो विश्वामित्रो धनेश्वरः ब्रह्मज्योतिर्वसुधर्मा महाज्योतिरनुत्तमः मातामहो मातरिश्वः नभस्वानाग्रः धृकः पुलसत्यपुलहोगस्त्य जातु कर्ण्यपराशरः निरावरणनिर्वारो वैरिञ्च्यो विष्टराष्ट्रवः आत्मभूर्निरनिरुद्धो त्रिज्ञानमूर्तिर्महायशः लोकवीराग्रणीवीरश्चण्ड सत्यपराक्रमः व्यालकल्पो महाकल्पकल्पवृक्षकलाधरः कलङ्करिष्णुरचलो रोजिष्णुर्विक्रमोन्नतः आयुर्शब्दपतिर्वाग्मी पल्वांशिकीसारथिः असंसृष्टो तिथिः शत्रुप्रमाथिपादपासनः वश्रुवा कव्यवाहा विश्वभोजनजप्यो जरादिश्मनो लोहिताश्वतनुपातः वृद्रश्वो नभो योनिः सुप्रीतिक् स्तहमित्स्रः निदाग्रहसत्पनु मेघभक्षः परपृज्जय सुखानील सुनिष्पन्नः सुरभिः शिशिरात्मकः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः अङ्गिरा गुरुरात्रेयो विमलो विश्ववाहनः पावना पुराजितकृस्त्रविद्यो नववारुणः मनुर्बुद्धि अहङ्कार क्षेत्रज्ञ क्षेत्रपालकः जमदाग्निर्जलनिधिर्विक्कालो विश्वगालयः अघोरो अनुत्तरो यज्ञशिष्टो निःश्रयसप्रदः शैलो गगनान् कुन्दभो दानवीररदिन्दमः चामुण्डो जनकश्चारुविलशयो लोकशल्यधृक् चतुर्वेदश्च चतुर्भावश्च चतुरप्रियः अमन्ययोथास् समामन्ययस्तिर्तीर्थदेवः शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्णयको न्यायी न्यायगम्यो निरञ्जनः सहस्रमूर्धदेवेन्द्र सहस्रशास्त्रप्रभजनः मुण्डो विरूपो विकृतो दण्डी दानी गुणोत्तमः पिङ्गलाक्षो जनाध्यक्षो नीलग्रीवो निरामयः सहस्रबाहुः सर्वेश शरण्यः सर्वलोकधृक् पद्मासनः परं ज्योति पारम्पय्यफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचिक्षणः परावर्ग्यो वरदो वर्णेश्वरमहास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामित्रो देवासुरमहेश्वरः देवासुरेश्वरो दिव्यो देवासुरमहाश्रया देवदेवो नयो चिन्तयो देवात्मात्मसम्भवः सधो महासुरव्याघ्यो देवसिंहो दिवाकरः विबुद्धग्राचरः श्रेष्ठ सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखी श्रीपर्वतप्रियः वज्रहस्ता सिद्धखड्गो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नन्दी नन्देश्वरोऽनन्तो नग्नव्रतधरशुचिः लिङ्गाध्यक्ष सुराध्यक्षो युगाध्यक्षो युगापः स्वधाम स्वगतः स्वर्गी स्वरः स्वरमयि स्वनः बाणाध्यक्षो बीजकर्ता धर्मकृतधर्मसम्भवः
दम्भो लोभो अर्थिविचुम्बुः सर्वभूतमहेश्वरः समशाननिलयस्त्रयक्षः सेतुर्प्रीतिमाकृतिः लोकोत्तरस्वटुको लोकस्त्र्यम्बको नागभूषणः अन्धकारिर्मखद्रेषि विष्णुरन्धर्पातनः हीनद्रोषो शैगुणो दक्षारे पूषदन्तभितः धुर्जटी खड्गपरशु सकलो निशकलो नघ अकाल सकलाधरः पाण्डुराभो मृडो नटः पूर्णः पुर्यता पुण्यः सुकुमारः सुलोचनः सन्मार्गभिः प्रियोर्धूर्तः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थ करो जटिलो नियमेश्वरः जीवान्तकरो नित्यो वसुरेता वसुप्रदः सद्गतिसिद्धिदः सिद्धि सजाति खलकण्टकः कलाधरो महाकालभूत सत्यपरायणः लोककल्याणकर्ता च लोकोत्तरसुखालयः चन्द्रसजीवन शास्ता लोकग्रहो महाधृक् लोकबन्धुर्लोकनाथ कृतज्ञ कृतिभूषितः अनपायोऽक्षराकान्त सर्वशास्त्रभृगान्वरः तेजोमयि धुतिधरो लोकमानि घृणान्वः शुचिस्मति प्रसन्नात्मा हराजयो दुरतिक्रमः ज्योतिर्मयो जगन्नाथो निराकारो जलेश्वरः तुम्भवीणो महाकायो विशोकाशोकनाशनः त्रिलोकपतिर्लोकेश सर्वायुधिर्धोक्षजः अव्यक्तलक्षणो देवो व्यक्तो व्यक्तो विशाम्पतिः परशिव वसुरसारो मानधरो यमः ब्रह्मा विष्णुप्रजापालो हंसो हंसगतिर्वयः वेदा विधाता धाता च सृष्टा हर्ता चतुर्मुखः कैलासशिखरावासी सर्ववासी सदा गतिः हिरण्यगर्भो द्रुहिणो भूतपालोऽथ भूपतिः सद्योगी योगविद्योगी वरदो ब्राह्मणप्रिया देवप्रियो देवनाथो देवको देवचिन्तकः विष्माक्षो विरूपाक्षो वृषदो वृषवर्धनः निर्ममो निरहङ्कारो निर्मोह निरुपद्रवः दर्पः दर्पदो दृप्तः सर्वार्थपरिवर्तकः सहस्रांचिर्भूतिभूषा स्निग्धः प्रकृतिदक्षिणः भूतभव्यभवनाथो विभवो भूतिनाशनः अर्थोऽनर्थो महाकोशा परकार्यकपण्डितः निशिकण्टकः कृतनन्दो निर्व्याजो व्याजमर्दनः सत्त्वावंशसात्विकः सत्यकृतस्नेहकृतागमः अकम्पितो गुणग्राही नैकात्मा नैककर्मकृतः सुप्रीता सुखदा सूक्ष्मा सुकरो दक्षिणानिलः नन्दीस्कन्दधरो धुर्यः प्रकटा प्रीतिवर्धनः अपराजिता सर्वसहो गोविन्दा सत्यवाहनः अधृतस्वधृतसिद्धः पूतमूर्तिर्यशोधनः वरः शृङ्गी शृङ्गी बलवानेकनायकः श्रुतिप्रकाशः श्रुतिमानेन बन्धुर्नेकधृक् श्रीवत्सलः शिवारम्भः शान्तभृद् समो यशः भूयशो भूषणो भूर्तिर्भूकृत् भूतभावनः अकम्पो भक्तिकायस्तु कालहानिकलाविभुः सत्यव्रती महायागी नित्यः शान्तिपरायणः परार्थवृत्तिवरदो विरक्तस्तु विशारदः शुभदा शुभकर्ता च शुभनामा शुभस्वयम् अनर्थितो गुणग्राही ह्राकर्ता कनकप्रभा स्वभावभद्रो मध्यस्था शत्रुघ्नो विघ्ननाशनः शिखण्डी कवची शूली जटी मुण्डी च कुण्डली अमृत्यु सर्वदृक् सिंहा तेजो शर्मी जरोषिर्महामणिः असाङ्ख्यो प्रमेयात्मा वीर्यवान् वीर्यकोविदः वेदश्च वियोतात्मा
सप्तवरमुनीश्वरः अनुत्तमो दुराधर्षो मधुरा प्रियदर्शनः सुरेशः शरणः शर्व शाब्दः प्रपतः वरः कालपक्षा कालकाला सुकृतिकृतवासुकिः महिष्वासो महीभर्ता निशक्लङ्को वृषङ्खलः ध्रुमणिस्तरः स्तरणिर्धन्य सिद्धिधा सिद्धिसाधनः विश्वता संप्रवृत्तस्तु व्योढो रस्को महाभुजः सर्वयोनिर्निरार्तङ्गो नरनारायणप्रियः निर्लेपो यतिसङ्गात्मा निर्व्याङ्गो व्यङ्गनाशनः सतव्यस्तुतिप्रियः स्तोता व्याप्तमूर्तिर्निराकुलः निरवध्यमयोपायो विद्याराशिष्ट्वसत्कृतः प्रशान्तबुद्धिर्षुणः सङ्ग्रही नित्यसुन्दरः व्याघ्रो धुर्यो धात्रीशः सङ्कल्पः शर्वरीपतिः परमार्थगुरुदत्तः शूरिराश्रितवत्सलः सोमो रसज्ञो रसदा सर्वस्वत्ववलम्बनः एवं नाम सहस्रेण तुष्टवा हिमहरं हरि प्रार्थ्यमासं शम्भुवे पूजयमास पङ्कजः ततः स कौतुकी शम्भुश्चारचरितं द्रजः महाद्भुतं सुखकरं तदेव शृणुतदारात्। इति श्रीशिवमहापुराणे चतुर्थ्यां कोटिरुद्रसंहितायां शिवसहस्रनाम वर्णनं नाम पञ्चोत्रिंशोऽध्यायः। ॐ नमः शिवाय। शिवजी सदा सहाय। ॐ नमः शिवाय। गुरुजी सदा सहाय। गुरुजी, मुझसे पाठ करने में कुछ भी भूल हुई है तो मुझे क्षमा करना गुरुदेव।